व्यासं शुकं गौडपदं महान्तं गोविंद योगीन्द्र मथास्य शिष्यं श्री शंकराचार्यम् अथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्री चंद्रशेखरगुरुं प्रणमामि मुदान्वहम्। देवे देहे च देशे च भक्त्यारोग्य सुखप्रदं बुध पामर सेव्यन्तं श्री जयेन्द्रं नमाम्यहम्। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। श्रीचरणानाम् अनुग्रहेण गुरुपरंपरा अनुग्रहेण च एतत् तुरीयाश्रम स्वीकरण कार्यक्रमः सम्यक् सम्पन्नः। सनातन धर्म संरक्षणार्थम् अद्वैत तत्व सिद्धान्तस्य प्रचारार्थं ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति औपनिषद तत्वस्य मतस्य प्रचारार्थं काञ्च्यां प्रतिष्ठापितस्य काञ्ची कामकोटिपीठस्य या गुरुपरंपरा अनुवर्तते तस्यां गुरुपरंपरायां अस्मत् परमगुरवः तथा गुरवश्च ये श्री श्री चंद्रशेखरेन्द्र सरस्वती शंकराचार्याः तथा अस्माकं गुरवः ये श्री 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 जयेन्द्र सरस्वती शंकराचार्याः एते सर्वेपि लोकोद्धारणार्थं लोकस्य उपकारार्थं धर्मस्य संरक्षणार्थं श्रुतिस्मृतिपुराणानाम् आलयं